मातृप्रीतिः। कस्मिंश्चित् ग्रामे यशोदा नाम काचित् महिला आसीत्। तस्याः राजेशः नाम पुत्रः आसीत्। यशोदा महता कष्टेन सम्पादितेन धनेन पुत्रं प्रीत्या पालितवती आसीत्। राजेशः मित्रैः सह क्रीडन् समयं यापयति स्म। परन्तु राजेशः किञ्चित् अंशम् अवलोकितवान् आसीत् यत् मम स्नेहिताः सर्वे पित्रोः साहाय्यं कुर्वन्तः सन्ति इति। मित्रैः इव मया अपि करणीयम् इति सः चिन्तयति स्म। परन्तु तस्य माता स्वपुत्रस्य कष्टम् ऐच्छन्ति पुत्रद्वारा अल्पम् अपि कार्यं न कारयति स्म। अतः राजेशः निश्चितवान् यत् अन्यं ग्रामं गत्वा वा मया कार्यं करणीयम् इति। एकस्मिन् दिने सः मातरम् अपि अनुक्त्वा गृहतः प्रस्थितवान् एव। प्रयाणं कुर्वन् राजेशः कञ्चित् ग्रामं प्राप्तवान्। तत्र कस्यचित् धनिकस्य गृहे उद्योगं प्राप्य कार्यं कर्तुम् उद्युक्तः अभवत् च। एवम् एव वर्षं यावत् कार्यकरणानन्तरं राजेशेन माता स्मृता। अतः सः मातरं द्रष्टुम् इच्छामि इति धनिकम् उक्तवान्। तदा धनिकः तस्मै एकं रजतस्य फलकं दत्त्वा एतत् जागरूकतया गृहं नयतु इति उक्तवान्। यदा राजेशः धनिकस्य गृहे कार्यं कुर्वन् आसीत् तदा तत्र विवाहद्वयं प्रवृत्तम् आसीत्। तदा धनिकः कर्मकरेभ्यः सर्वेभ्यः इच्छानुसारम् उपायनं दत्तवान् आसीत्। तत्काले राजेशः उपायनं न स्वीकृतवान् आसीत्। कृतस्य कार्यस्य निमित्तं वेतनम् अपि न स्वीकृतवान् आसीत् सः। अतः धनिकः तस्मै अधिकं रजतं दत्तवान् आसीत्। राजेशः रजतं रङ्कमेण बद्ध्वा तत् स्कन्धे स्थापयित्वा उत्साहेन ततः प्रस्थितवान्। अग्रे गमनसमये राजेशस्य मनसि भावः उत्पन्नः यत् स्कन्धे स्थितस्य रजतस्य भारः अधिकः अस्ति इति। किञ्चित् अग्रे गमनानन्तरं कश्चित् पुरुषः अश्वम् आरुह्य पुरतः आगतवान्। तं दृष्ट्वा राजेशः चिन्तितवान्, यदि मम समीपे तादृशः अश्वः स्यात् तर्हि अहम् अपि वेगेन गत्वा अचिरात् एव मातरं द्रष्टुं शक्नुयाम् इति। अतः सः अश्वचालकं पृष्टवान्, स्वामी, एतस्य अश्वस्य मूल्यं कियत् इति। अश्वं क्रेतुम् इच्छतः भवतः समीपे किं वा अस्ति इति राजेशं पृष्टवान् अश्वचालकः। तदा राजेशः स्वसमीपे स्थितं रजतम् अश्वचालकाय दर्शितवान्। सः अश्वचालकः रजतं दृष्ट्वा अश्वस्य दानम् अङ्गीकृतवान्। राजेशः रजतं तस्मै दत्त्वा अश्वं स्वीकृतवान्। अनन्तरम् अश्वम् आरुह्य उपविष्टवान् च। अनुक्षणम् एव अश्वः वेगेन धावनम् आरब्धवान्। तस्य वेगस्य नियन्त्रणं कर्तुम् अपेक्षितदिशि अश्वं चालयितुं वा राजेशः न शक्तवान्। मार्गे कश्चन गोपालकः राजेशस्य परिस्थितिं दृष्ट्वा अश्वस्य पुरतः आगत्य स्थितवान्। महता कष्टेन अश्वं स्थगितवान् च। तावता क्रुद्धः अश्वः शरीरं कम्पयन् राजेशं पतितवान्। गोपालकः तम् उत्थाप्य, भवान् तु वामनः अस्ति, भवान् किमर्थम् अश्वचालनं करोति? एतम् अश्वं कुतश्चित् चोरितवान् वा भवान् इति पृष्टवान्। राजेशः प्रवृत्तं सर्वं तम् उक्तवान्। भवता दोषः कुतः अस्ति?
एतम् अश्वं दृष्ट्वा भवतः मातुः सन्तोषः न भवेत्। अश्वं विना भवान् धेनुं यदि नयेत् तर्हि भवतः माता क्षीरेण दधि कुर्यात्। इदानीम् अपि कालः न अतीतः। भवान् अश्वं मह्यं दत्त्वा धेनुं नयतु इति उक्तवान् गोपालकः। राजेशः तस्य वचनम् अङ्गीकृत्य अश्वं गोपालकाय दत्त्वा धेनुं स्वीकृत्य ततः प्रस्थितवान्। परन्तु गोपालकः राजेशाय कृशां वृद्धां धेनुं दत्तवान् आसीत्। मध्याह्नसमये राजेशस्य महती बुभुक्षा अभवत्। सायंकालः यदा भविष्यति तदा धेनुः क्षीरं दास्यति इति भाति। तत् पीत्वा बुभुक्षां निवारयिष्यामि इति राजेशः चिन्तितवान्। सूर्यास्तसमये राजेशः अजानां समूहस्य समीपं गतवान्। सः अजपालकं पृष्ट्वा एकं कलशं स्वीकृत्य दोहनम् आरब्धवान्। तदा धेनुः पादेन तं प्राहरत्। एतत् सर्वं दृष्ट्वा अजपालकः हसन्, एषा वृद्धा धेनुः अस्ति, एषा भवते क्षीरं न ददाति। भवान् कुतः एताम् आनीतवान् इति पृष्टवान्। तदा राजेशः प्रवृत्तं सर्वम् अजपालकम् उक्तवान्। सर्वं श्रुत्वा अजपालकः, कोऽपि भवन्तं वञ्चितवान्। भवान् एतां धेनुम् अत्रैव त्यजतु। अहं भवते एकाम् अजां ददामि। सा तु भवते उत्तमं क्षीरम् अपि ददाति। अग्रे एतस्याः कारणतः भवतः गृहे अजसमूहः एव भविष्यति इति उक्त्वा एकाम् अजां राजेशाय दत्तवान्। अनन्तरं तस्याः एव अजायाः क्षीरं पातुं दत्तवान् च। तस्मात् सन्तुष्टः राजेशः अजां स्वीकृत्य ततः प्रस्थितवान्। किञ्चित् दूरं यदा गतं तदा सा अजा राजेशेन सह गमनं निराकुर्वती पृष्ठतः एव गन्तुं प्रयतमाना उच्चैः आक्रोशनम् आरब्धवती। ताम् अग्रे नेतुं राजेशस्य शक्तिः न आसीत्। तावती काले कश्चित् जनः हस्तेन कुक्कुटं गृहीत्वा तेन मार्गेण आगतवान्। राजेशं पृष्टवान् च, भोः, भवान् किमर्थम् एतावत् कष्टम् अनुभवन् अस्ति? एषा अजा भवदीया न वा इति। पुनः राजेशः स्वकथां तं जनं निवेदितवान्। सः जनः सर्वं श्रुत्वा, भवतः ग्रामः इतोपि दूरे अस्ति। एताम् अजां तावत् दूरं भवान् नेतुं न शक्नोति। अतः भवान् एताम् अजां मह्यं दत्त्वा एतं कुक्कुटं नयतु। एषः कुक्कुटः प्रतिदिनं 10 अण्डानि ददाति। केषुचित् एव दिनेषु भवतः गृहं कुक्कुटैः पूर्णं भविष्यति। तदा भवतः मातुः अपि अतीव सन्तोषः भविष्यति इति। तस्य अभिप्रायम् अङ्गीकृत्य राजेशः एतस्याः अजायाः पीडा मास्तु इति चिन्तयन् तस्मै अजां दत्तवान्। कुक्कुटेन सह ततः प्रस्थितवान् च। कुक्कुटः अण्डं न ददाति इत्यपि ज्ञानं न आसीत् राजेशस्य। एवम् एव अग्रे गमनानन्तरं किञ्चित् ग्रामं प्राप्तवान् राजेशः। तत्र कश्चित् अनेकान् खड्गान् निकषस्य उपरि आघर्षयन् निशितान् करोति स्म। राजेशः तत्रैव स्थित्वा तेन क्रियमाणं कार्यं पश्यन्, भवान् किं करोति इति पृष्टवान्। खड्गान् निशितान् कुर्वन् अस्मि अहम्। एतस्मात् धनं सम्पादयितुं शक्यते। एतत् अपि किञ्चित् विशिष्टं कार्यम् इति राजेशम् उक्तवान् सः जनः। मम समीपे अपि एतादृशी शिला अस्ति चेत् उत्तमं भवेत् इति उक्तवान् राजेशः।
तदा सः जनः उक्तवान्, मम समीपे अन्या शिला अस्ति। यदि भवान् इच्छति तर्हि तां भवते दास्यामि इति। मम समीपे कुक्कुटाकृते अन्यत् किमपि नास्ति इति उक्तवान् राजेशः। तत् श्रुत्वा सः जनः, चिन्तां मा करोतु, भवान् कुक्कुटम् एव ददातु, अहं निकषोपलं ददामि इति उक्त्वा निकषं राजेशाय दत्तवान्। अनन्तरं राजेशः तं निकषं स्वीकृत्य ग्रामं प्राप्तवान्। सः मातरम् उक्तवान्, धनिकेन दत्तं रजतं दत्त्वा एतादृशीं विशिष्टां शिलां प्राप्तवान् अहम् इति। तस्य तत् वचनं श्रुत्वा माता, अहो कीदृशः मूर्खः अस्ति भवान्, उपयोगरहिताम् एतां शिलाम् आनीतवान् खलु भवान्। भवतु नाम, रजतं नष्टं चेदपि चिन्ता नास्ति, भवान् सुरक्षितम् आगतवान् खलु, तेनैव मम अतीव सन्तोषः इति राजेशम् उक्तवती। अनन्तरं राजेशः मातुः मार्गदर्शनस्य अनुगुणम् उत्तमरीत्या कार्यं कुर्वन् धनं सम्पादितवान्। तेन धनेन मातरम् अपि सुखेन पालितवान् सः। कथा समाप्ता।